सरस्याय च सरस्याय च सरस्याय च नमो नमः नाद्याय नमो नमो नाद्याय च नाद्याय च वैशन्ताय च नमो नमः गोप्याय नमो नमः गोप्याय च भट्याय च नमो नमस्ते नमः वर्ष्याय नमो वर्ष्याय च वर्ष्याय च नमो नमस्ते नमः मेघ्याय नमो मेघ्याय च विद्युत्याय नमो नमस्ते नमः ध्रियाय नमो नमः ध्रियाय च तप्याय नमो नमस्ते नमः वात्याय नमो वात्याय रेष्प्रियाय च नमस्ते नमः वास्तव्याय नमो वास्तव्याय सोमाय नमो नमः सोमाय च रुद्राय च नमो नमस्ते नमः आम्राय नमो नमः साम्राय च ऋणाय च नमो नमस्ते नमः शङ्गाय नमो नमः शङ्गाय